श्रीदुर्गा सप्तशती अथ प्रथमोऽध्यायः। प्रथमचरित्रम्। ओम्। प्रथमचरित्रस्य ब्रह्मा ऋषिः, महाकाली देवता, गायत्री छन्दः, नन्दा शक्तिः, रक्तदन्तिका बीजम्, अग्निस्तत्त्वम्, ऋग्वेदस्वरूपम्। श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रपारायणे विनियोगः। ध्यानम्। ओम्। खड्गम् चक्रगदेषु चापपरिघान्, शूलम् भुषुण्डीम् शिरः, शङ्खम् सन्दधतीम् करैस्त्रिनयनाम्, सर्वाङ्गभूषावृताम्, नीलाश्मद्युतिमास्य पाददशकाम्, सेवे महाकालिकाम्। यामस्तौ स्वपिते हरौ कमलजो, हन्तुम् मधुम् कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच। सावर्णिः सूर्यतनयो यो मनुकथ्यते क्षमः, निशामय तदुत्पत्तिम् विस्तराद्गदतो मम। महामायानुभावेन यथा मन्वन्तराधिपः, स बभूव महाभागः सावर्णिस्तनयो रवेः। स्वारोचिषेन्दरे पूर्वम् चैत्रवंशसमुद्भवः, सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले। तस्य पालयतः सम्यक् प्रजाः पुत्राणि पौरसान्, बभूव शत्रवो भूपाः कोला विध्वंसिनस्तदा। तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः, न्यूनैरपि स तैर्युद्धे कोला विध्वंसिभिर्जितः। ततः स्वपुरमायातो निजदेशाधिपोऽभवत्, आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः। अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः, कोशो बलम् चापहृतम् तत्रापि स्वपुरे ततः। ततो मृगया व्याजेन हृतः स्वाम्यः स भूपतिः, एकाकी हयमारुह्य जगाम गहनम् वनम्। स तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः, प्रशान्तश्वापदाकीर्णम् मुनिशिष्योपशोभितम्। तस्थौ कञ्चित् सकालम् च मुनिनादेन सत्कृतः, इतश्चेतश्च विचरन्स्तस्मिन् मुनिवराश्रमे। सोऽचिन्तयत्तदा तत्र मम त्वाकृष्टचेतनः, मत्पूर्वैः पालितम् पूर्वम् मया हीनम् पुरम् हि तत्। मद्भृत्यैस्तैरसद्भृत्यैर्धर्मतः पाल्यते न वा, न जाने स प्रधानो मे शूरहस्ती सदा मदः। मम वैरिवशय्यातः कान् भोगानुपलप्स्यते, ये ममानुगता नित्यम् प्रसादधनभोजनैः। अनुवृत्तिम् ध्रुवन्तेऽद्य कुर्वन्त्यन्यमहीभृताम्, असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततम् व्ययम्। सञ्चितः सोऽति दुःखेन क्षयम् कोशो गमिष्यति, एतच्छान्यच्च सततम् चिन्तयामास पार्थिवः। तत्र विप्राश्रमाभ्यासे वैश्यमेकम् ददर्श सः, सपृष्टस्तेन कस्त्वम् भो हेतुश्चागमनेत्रकः। सशोक इव कस्मात् त्वम् दुर्मना इव लक्ष्यसे, इत्याकर्ण्यवचस्तस्य भूपते प्रणयोदितम्। प्रत्युवाच स तम् वैश्य प्रश्रयावनतो नृपम्। वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाम् कुले, पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः, विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनम्। वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः, सोऽहन्न वेद्मि पुत्राणाम् कुशलात्मिकाम्।
प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किन्नु तेषां गृहे क्षेममक्षेमं किन्नु साम्प्रतम् कथन्ते किन्नु सद्वृत्ता दुर्वृत्ता किन्नु मे सुताः राजोवाच यैर्निरस्तो भवां लुब्धैर्पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसम् वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सन्त्यद्यपि तस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवलं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि कियन्न मनस्तेषवप्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा दुतौ यथा न्यायं यथार्हन्तेन संविदम् उपविष्टौ कथाकाश्चिच्चक्रतुर्वैश्य पार्थिवौ राजोवाच भगवंस्त्वामहं प्रष्टुमिच्छाम्येदं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागयाति चैवं पृथक् पृथक् दिवान्धा प्राणिनः केचिद्रात्रा बन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यं किन्तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यस्ततो भयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गान् चावचञ्चुषोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मानुषामनुजव्याघ्रसाभिलाषा सुतान् सति लोभात् प्रत्युपकाराय नन्वेतान् किन्न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विजा
यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बरा। ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम। देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते। योगनिद्रां यदा विष्णुर्जगत्येकार्णवीकृते आस्तीर्यशेषमभजत्कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ। सनाभिकमले विष्णो स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनम् तुष्टावयोगनिद्रान्तामेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयाम् विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः। ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यायानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पात्यत्रियो जगत् सोऽपि निद्रावशन्निदः कस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्चक्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहुहृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्त्वया मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः सदृशे च तौ
मधुकैटभौ दुरात्मानावतिवीर्यपराक्रमौ क्रोधरक्षे क्षणावत्तुम् ब्रह्माणम् जनितोद्यमौ समुत्थाय ततस्ताभ्याम् युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोऽस्मत्तो म्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टा मम वज्रावुभावपि किमन्येन वरेणात एतावद्धिवृतम् मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयम् जगत् विलोक्यताभ्याम् गदितो भगवान् कमलेक्षणः आवाञ्जहि न यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयम् प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः।